हरिः ओम्। नमः सूर्याय। इदानीं भवतां समीक्षां छात्राणां ज्योतिषानुरागिणां च स्नातकोत्तरपाठ्यक्रमेऽस्मिन् सुस्वागतम् अत्र वर्तते। ज्योतिषगणितस्य यः पाठ्यक्रमः प्रचलति, पाठ्यक्रमेऽस्मिन् दावत् यत् पञ्चदशपत्रं वर्तते स गणितीयप्रभागो वर्तते। गणितीयविषयाणां कीदृशं महत्त्वं वर्तते, कथं च तेषां संसाधनम् अस्माभिः कर्तुं शक्यते, एतादृशाः बहवः विषयाः अत्र विचारणीयाः सन्ति। अस्मिन् तावत् पत्रे अन्तिमं यत् तावत् अन्तिमो यः पाठः वर्तते स वर्तते पञ्चत्रिंशः पाठः। स तु परिशिष्टरूपेण वर्णितोऽस्ति। अत्र परिभाषाबाहुल्यात् गोलस्य तावत् गोलक्षेत्रे कीदृशी तावत् परिभाषा वर्तते, गोले कीदृग्वैशिष्ट्यं च वर्तते, किं किं च विशेषेण अध्ययनीयं वर्तते रेखागणिते, त्रिकोणमितौ, गोलीयरेखागणिते च, एतादृशाः बहवः विषयाः सन्ति येषां परिचर्चा अत्र भविष्यति इति। मित्राणि, एतस्य अतीव महत्त्वपूर्णं स्थानं वर्तते। सिद्धान्तग्रन्थानाम् अध्ययनात् प्राक् परिभाषा ज्ञानम अवश्यमेव करणीयम्। यतो हि ज्योतिषशास्त्रं पारिभाषिक पदबाहुल्यं वर्तते। पारिभाषिक पदज्ञानं विना तावत् ज्योतिषशास्त्रे तावत् तादृशी प्रवृत्तिर्न भवितुं शक्नोति। अतः अस्माभिः एतस्य अध्ययनम् अवश्यमेव करणीयम् इति। तत्र यदि पाठस्यास्य प्रयोजनम् उद्देश्यं वा अधिकृत्य अस्माभिः विचार्यते कीदृशानि सन्ति अस्य पाठस्य तावत् उद्देश्यानि, तर्हि पश्यन्तु अत्र बहूनि उद्देश्यानि सन्ति येषां चर्चा अत्र मया विधास्यते। मित्राणि, परिभाषा परिज्ञाने दक्षः भविष्यति, एवमेव पारिभाषिकपदानाम् उपपत्तिज्ञानेऽपि निपुणः भविष्यति, तथैव गोलीयविषयाणां क्षेत्रात्मकं स्थितिप्रतिपादने पटुः भविष्यति, तथैव विविधवृत्तीयस्थितीनां निरूपणे तावत् दक्षता आगमिष्यति, एवमिव बलनादीनां स्थितिं प्रतिपादने वा पटुः भविष्यति। अर्थात् बलनानां संस्कारः तावत् कीदृक् करणीयः, कथं च अस्माभिः एतेषां संसाधनं करणीयम्, एतादृशाः बहूनि उद्देश्यानि सन्ति येषां परिपूर्तिः अत्र भवति इति। मित्राणि, प्रथमे तावत् एतस्य परिचयः मया उपस्थाप्यते, पश्यन्तु। वस्तुतः रेखाजनितस्य धरातले कथं मेलनं भवेत् इति परिज्ञाने कीदृशी युक्तिः भवति इति, विषयज्ञानम् अत्र समासेन प्रतिपादितमस्ति। तत्र धरातलस्य द्वितीयरेखावशात् तुल्यसम्बन्धितं समग्रम् अपि विवेचनम् अत्र कृतमस्ति। रेखाधरातलस्य सम्बन्धः परस्परः कथं भवति इति एतादृशाः बहवः विषयाः सन्ति येषां तावत् स्पष्टीकरणम् अत्र भवितुं शक्नोति। प्रारम्भे तावत् परिशिष्टस्य अध्ययनम् अस्माभिः क्रियते चेत् पश्यन्तु भूमेः स्वरूपं कीदृशं वर्तते, महत्त्वपूर्णं। यतोहि कस्यापि आकाशीयपिण्डस्य गणना यदि अस्माभिः क्रियते चेत् तत्र प्रमुखो भवति भूमेः परिज्ञानं। कुतो अस्माभिः एतस्य ज्ञानं क्रियते, कुत्र अस्थितो वर्तते, तर्हि यत्र अस्माभिः स्थितो भव यत्र वयं तिष्ठामः तस्य स्थितिः कीदृशी भवति, स्वस्थानपदेन किम् अवगम्यते इति। अतः तस्मिन् विषये आचार्येण उच्यते भूमे पिण्डो गोलाकारः, तस्य मध्ये भूकेन्द्रमिति उच्यते। भूपिण्ड आकाशे स्वगत्या निराधारोऽस्ति, यथा इत्यस्मिन् प्रसङ्गे वर्णितम् अपि वर्तते। पश्यन्तु कीदृशं स्वरूपं भूमेः तावत् वर्तते, तेन अस्माभिः बहु विषयाणां ज्ञानं सारल्येन कर्तुं शक्यते। एवमेव भूगोलस्य समन्ताद् उपरि क्रमेण भूवायु तावत् तद्वशादेव वह्नि चन्द्र बुध शुक्र सूर्य भौम भूगुरु शनि नक्षत्राणां मण्डलानि क्रमशः सन्ति। यथा पश्यन्तु अस्मिन् तावत्
ग्रह कक्षायाम किम किम च निदर्शितम अस्ति आज सब सर्व सर्व तावत आकाशस्य मध्ये ईश्वर शक्त्या स्थितो वर्तते यम या स्थिता वर्तते यम भूमि ततो उपरि चंद्रस्य कक्षा वर्तते ततो उपरि बुधस्य कक्षा वर्तते ततः शुक्रस्य एवमिव सूर्यस्य पुनश्च उपरि भौमस्य ततो उपरि गुरुः ततो उपरि शनिः सर्वोपरि यस्य कक्षा वर्तते नक्षत्राणां परि कक्षा वर्तते एवम् अत्र ज्ञातुम् अस्माभिः शक्यते। वस्तुतः अर्धवृत्तं स्वव्यासरेखोपरि भ्राम्यमाणं गोलम् उत्पादयति इति अयं गोलः भवति इति एतस्य सिद्धान्तः गोलपदेन किम् अवगम्यते भवद्भिः तावत् सारल्येन द्रष्टुं शक्यते। यत्र मित्राणि स्वस्थानं कुत्र भवति यथा गोले बहु चर्चितम् अस्ति बहुत्र उचितम् उक्तमपि वर्तते तर्हि भूमिपृष्ठे यो जनो यत्र तिष्ठति तत् तस्य पृष्ठस्थानम् अथवा स्वदेशः कथ्यते यथा स्वस्थानमिति पश्यन्तु द्रष्टा स्वयमेव दृश्यते अस्मिन् गोले तस्य यत्र द्रष्टा तिष्ठति तस्यैव तस्य स्वस्थानं भवति इति अस्मिन् चित्रे स्वयमेव दर्शितम् अस्ति। तद्वशात् एतस्य ज्ञानम् एतादृशानां पदार्थानां ज्ञानं सारल्येन अस्माभिः कर्तुं शक्यते। भूकेन्द्राद् स्वपृष्ठस्थानं स्पृशत् सूत्रम् आकाशमध्ये यत्र लग्नं तत् तस्य खमध्यं खस्वस्तिकं वेति एवमत्र उक्तम् अस्ति। पश्यन्तु भूकेन्द्राद् भूगर्भात् यद् सूत्रम् आकाशे गतं वर्तते तत्र यः तिष्ठति यस्य स्वदेशः वर्तते ततो सुखस्वस्तिकम् इति उक्तम् अस्ति। एवम् अनुमीयते किम् अनुमीयते यत् प्रत्येकेषां जनानां तावत् स्वदेशस्थानं पृथक् पृथक् भवति तद्वशादेव खस्वस्तिकं खस्थानमपि खमध्योपि पृथक् पृथक् भवति अतो तद्वशादेव इदम् अन्तरम् अस्माभिः ज्ञातुं शक्यते। इदानीं ध्रुवस्थानस्य चर्चा वर्तते पश्यन्तु तत्र तारारूपेण एतयोः द्वयोः ध्रुवयोः तावत् परिचर्चा अत्र दृश्यते। किमुच्यते तावत् अत्र दध्रु दक्षिणध्रुवो भवति ओध्रु उत्तरध्रुवो भवति भूकेन्द्रमपि भवति एकं सूत्रं वर्धितं भवति तत् सूत्र 80-100% तावत् लगति तो उत्तर ध्रुवो यत्र भवति ततो 80-100% तावत् दक्षिणध्रुवस्य स्थानं सुनिश्चितं भवति। अत्र परिचयरूपेण ओध्रु उत्तरध्रुवः दध्रु अर्थात् दक्षिणध्रुवः भवति इति। मित्राणि स्वखमध्यात् नवत्यंशेन विहितं व्रतं यद् भवति तद् गर्भक्षितिजं व्रतं भवति। क्षितिजव्रतस्य परिकल्पनापि एतादृशी एव कृता वर्तते। पश्यन्तु तावत् यस्य स्वखमध्यात् नवत्यंशेन विधीयमानं यत् व्रतं भवति तद्भवति किमिति क्षितिजव्रतं। स्पष्टतया क्षितिजव्रतस्य संरचना दृश्यते। क्षितिजात् उपरि या कापि घटना भवति आकाशस्य स्थितीनां यद् निदर्शनं भवति स तु स्पष्टतया अस्माभिः द्रष्टुं शक्यते। क्षितिजाधौ गतत्वात् अस्माभिः तादृशानां ग्रहाणां ताराणां च ज्ञानम् अस्माभिः न कर्तुं शक्यते। अत्र क्षितिजावधि तावत् ध्रुवतारायाः उन्नतिः तावन्तो अक्षांशः एवमेव ध्रुवात् नवत्यंशेन विहितं व्रतं नाडीव्रतं भवति इति तदेव विश्वं व्रतं कालव्रतम् अपि ईरितम् अस्ति। अर्थात् अत्र नाडीव्रतस्य महत्त्वं वर्णितं वर्तते। कस्मात् ध्रुवस्थानात् नवत्यंशे विधीयमानं यत् व्रतं वर्तते यस्य गमनं पूर्वापरं गतं भवति तस्य नाम नाडीव्रतम् इति भवति। वस्तुतः नाडीव्रत इति कथ्यनेन नाडीनां घटिपलादिकानां संज्ञानम् अत्रैव अस्मिन्नेव व्रते भवति यतोस्मादेव कारणात् नाडीबोधकोऽयं बोधकमिदं व्रतं भवति अतः नाडीव्रतम् इति संज्ञा आचार्यैः दत्तम् अस्ति। तावत् एतस्य स्थिरत्वं तावत् परिकल्पितम् अस्ति कथमिति
द्वयोः ध्रुवयोः स्थानमपि स्थिरं वर्तते, अतः नाड़ी वृत्तस्य स्थितिरपि स्थिरा एव प्रकल्पिता वर्तते। अग्रे यदि अस्माभिः विचार्यते मित्राणि, स्वखमध्य ध्रुवयोर् गतं वृत्तं याम्युत्तरवृत्तं भवति इति। एवं पश्यन्तु, याम्युत्तरवृत्तं कुत्र भवति, तर्हि द्वयोः ध्रुवयोः गतं खमध्यगतं च यद्वृत्तं भवति तद्भवति याम्योत्तरवृत्तं। वस्तुतः वेधशालायां वेधप्रक्रियायां याम्योत्तरलङ्घनस्य अतीव महत्वपूर्णं स्थानं भवति। यदा रवि तावत् मध्याह्ने भवति स तु याम्योत्तरे एव तिष्ठति, तर्हि पृथक् पृथक् देशस्थानां पृथक् पृथक् देशीयजनानां कृते याम्युत्तरस्थानमपि पृथक् पृथक् भवति इति, तद्वशात् मध्याह्नोपि पृथक् पृथक् भवत्येव। अग्रे यदि अस्माभिः विचार्यते याम्युत्तरवृत्ते क्षितिजे यत्र लग्नं तत् समस्थानं भवति, समस्थानात् नवत्यंशेन विहितं वृतं पूर्वापरवृतं समवृतं वा इति उच्यते। समस्थानं पूर्वापरवृतं च, पश्यन्तु तत्र याम्युत्तरवृत्तं यत्र क्षितिजे लगति तत्र दक्षिणसमस्थानम् उत्तरसमस्थानं च द्वयमपि निर्धारितं वर्तते। तर्हि समस्थान ज्ञानादेव तावत् अन्येषां स्थितीनां संसाधनं कर्तुं शक्यते। अतः स्पष्टतया भवद्भिः अस्मिन् तावत् चित्रे इदं सर्पमपि निर्दिष्टमस्ति यत् समस्थानं कुत्र वर्तते, क्षितिजं च कुत्र वर्तते, नवत्यंश परिमितं अन्तरं कथम् अनुमुनितं वर्तते, एवं च उत्तरसमस्थानात् वा दक्षिणसमस्थानात् नवत्यंशेन विधीयमानं यद्वृत्तं तद्भवति पूर्वापरवृत्तं, तस्यैव नाम सममण्डलम् अपि वक्तुं शक्यते। अतः आचार्येण एतस्य चर्चा अपि तथैव कृता वर्तते। इदानीं पूर्वापरस्वस्तिकं कोणविरुद्धं च, पूर्वापरस्वस्तिकं पश्यन्तु तावत् एतस्य स्वरूपं कथं दृश्यते, दक्षिणसमस्थान उत्तरसमस्थान तद्वशात् तावत् कोणीय अन्तर्वशात् कोणस्थान चतुष्टयं पूर्वस्वस्तिकात् पश्चिमस्वस्तिकात् सर्वध्यानसान्तरे गेयं, तद्गत वृत्तस्य तावत् स्थिति कोणवृत्त कोण स्थिति तावत् कोणवृत्तरूपेण परिगणिता वर्तते। अतः अस्माभिः अनेन गोलात्मक क्षेत्रेण तावत् सारल्येन दक्षिणसमस्थानम् उत्तरसमस्थानं च ज्ञातुं शक्यते। पश्यन्तु तावत् अस्मिन् क्षेत्रे क्षेत्रपरिचयः, को एकं पू को द्वितीयं क्षितिवृत्तं भवति, द समस्थानम् उ समस्थानं दक्षिणोत्तरसमस्थाने, ख ख ऊर्ध्वाधुर्खमध्यौ भवता, ख पु प ख पूर्वापरवृत्तं भवति, पु इति पूर्वस्वस्तिकं, प इति पश्चिमस्वस्तिकं, द को एकम् अर्थात् उ को द्वितीयं यत् सराब्ध्यंसन्तनं चापं भवति, एवमेव ख को एकं ख तत्तुल्यं भवति, ख को को द्वितीयं ख, ख एवं ख को तृतीयं ख एवं ख को चतुर्थ ख, एतानि चत्वारि कोणवृत्तानि जायन्ते, येषां चर्चा मया पूर्वमपि कृतम् अस्ति। इदानीं पूर्वापरनाडीवृत्तयोः पूर्वदिशि सम्पातः पूर्वस्वस्तिकं वक्तुं शक्यते, तथा च पश्चिमदिशि सम्पातः पश्चिमस्वस्तिकम् इति भवति इति। वस्तुतः ध्रुवस्थानात् पूर्वपश्चिमस्वस्तिकगतं वृत्तम् उन्मण्डलं वृत्तं भवति, वा निरक्षखमध्यात् नवत्यंशेन विहितं वृतं निरक्षक्षितिजम् उन्मण्डलं वा इति। उन्मण्डलस्य जाम्योत्तरेण सौम्यदिशि सम्पात उत्तरध्रुवबिन्दुः तथा च दक्षिणदिशि सम्पातो दक्षिणध्रुवबिन्दुर्व्यवह्रियते। याम्योत्तरेण क्षितिजवृत्तस्य सौम्यजाम्ययोः सम्पातौ क्रमशः सौम्यजाम्यसमस्थाने भवतः, तथा च पूर्वापरवृत्तेन याम्योत्तरवृत्तस्य ऊर्ध्वाधसम्पातो ऊर्ध्वाधखस्वस्तिकक्रमशः अर्थात् ऊर्ध्वसम्पात ऊर्ध्वखस्वस्तिकम् अधःसम्पातश्च अधःस्वखस्वस्तिकम् इति कथितम् अस्ति। एवमेव नाडीवृत्तेन जाम्युत्तरवृत्तस्य ऊर्ध्वाधसम्पातौ
ऊर्ध्वाधो निरक्षक स्वस्तिके क्रमशो भवतः। अत्र उत्तर ध्रुवात जाम्ये जाम्य ध्रुवात सौम्ये जीनांशांतरे जाम्युत्तरवृत्ते कदम्बस्थानं परिकल्पितमस्ति। कदम्बस्थानात् नमत्यंशेन भीतं व्रतं किं भवति? क्रान्ते व्रतं भवति। नारी क्रान्ते व्रतसंपातौ प्रथमापरे तावत् गोलसन्धि गोलसन्धितो नवत्यंशेन भीतं व्रतं अयन प्रोत व्रतम् इति कथितमस्ति। अत्र यथा क्रांति व्रतस्य स्वरूपं निर्दर्शितम् अस्ति, पश्यन्तु ध्रुवस्थानात् चतुर्विंशत् अंशान्तरे तावत् कदम्ब नामक तारायाः भ्रमणं भवति, ततो कदम्ब तारकात् नवत्यंशेन विधीयमानं यद् वृत्तं भवति तद् भवति क्रांति वृत्तं। तस्मिन्नेव वृत्ते रविः चलति, अंशादिकं सर्वाधिकं मानं कला अंश विकलादिकं मानं च अस्माभिः तस्मिन्नेव व्रीते गृह्यते, यथा परिचयरूपेण क क कदम्बस्थानं क कदम्बतारा ध्रुव क जीनांशचापम् इति स्वीकृतम् अस्ति। इदानीम् ईशानादिकोणस्य कोणस्यानयन्मुखमध्य गतप्रोतव्रतं कोणव्रतम् इति, एवं चतुष्टये कोणेषु गते द्वे कोणे वृत्ते तावत् भवतः तयेव विदिग्व्रतम् इति कथितमस्ति, यथा पूर्वपरस्वास्तिके कोणव्रतं च। पश्यन्तु अत्र अस्मिन् चित्रे तावत् समस्थानम् उत्तरसमस्थानं दक्षिणसमस्थानं वशात् च कोणस्य स्थितिपि निर्दिष्टा वर्तते, यथा को एक पु को क्षितिजव्रतं द समस्थानं समस्थानं ख पु प ख पूर्वापरव्रतं पु पूर्वस्वस्तिकम्। अनेन प्रकारेण अस्मिन् व्रते परिचयोऽपि दत्तमस्ति। वस्तुतः ग्रहोपरि यत्तथा खमध्यगतं व्रतं दृग्व्रतं तत्तच्छलं भवति, अर्थात् ऊर्ध्वाध खस्वस्तिक तावत् हिलक प्रोत व्रतं यत्र यत्र ग्रहो गच्छति तत्र तत्र निवेशितं तद् दृग्व्रतत्वेन व्यपदिश्यति। एवमेव ध्रुवद्वय प्रोतव्रतं ध्रुव प्रोतव्रतम् इति व्यवह्रियते, तदेव ग्रहगतं तावत् तद्ग्रहगत ध्रुवप्रोतव्रतं भवति इति, यच्च यद्गतं व्रतं तत् प्रोतव्रतम् इति उच्यते। यथा समस्थानद्वये गतं व्रतं किं भवति? समप्रोतव्रतम्। एवमेव कदम्बद्वये गतं व्रतं कदम्बपूर्तं, ध्रुवस्थानगतं ध्रुवप्रोतव्रतम्, एवं तावत् प्रोतानां परिगणना भवति इति। ग्रहगत ध्रुवप्रोतव्रते ग्रहात् नाडीव्रतावधि क्रान्त्यंशाः भवन्ति, क्रान्त्यंशून् नवत्यंशाः तावत् द्विज्याचापांशाः जायन्ते। एवं ध्रुवस्थानाद् द्विज्याचापांशेन भीतं व्रतम् अहोरात्रव्रतं भवति। एवं भूतानि त्रीणि मेषादिराशित्रयस्य अहोरात्राणि नाडीव्रताद् उत्तरतः तान्येव विलोमेन कर्कादिराशित्रयस्था। एवं च नाडीव्रतात् दक्षिणतः त्रीणि तुलादिराशित्रयस्य तान्येव विलोमेन मकरादिराशित्रयस्यैव षड् अहोरात्रव्रतानि भवन्ति। एतानि लघुव्रतानि भूकेन्द्रे गमनागमनाभावान्यानि भूकेन्द्रगामिनी महद्व्रतानि इति उच्यन्ते। वस्तुतः ध्रुवस्थानात् जीनांशेन भीतं व्रतं किम् उक्तं? कदम्बभ्रमणव्रतं वर्तते। क्रान्तिव्रतस्य परिचालनं क्रान्तिव्रतस्य रचनापि तथैव भवति ध्रुकदम्बस्थानात्, अतः तस्य चित्रमपि प्रदर्शितम् अस्ति, तस्य ज्ञानम् अत्र चित्रमाध्यमेन अस्माभिः कर्तुं शक्यते। मित्राणि, इदानीं पृष्ठस्थानाद् तावद् गर्भक्षितिजस्य समानान्तर्भीतव्रतं पृष्ठक्षितिजव्रतं भवति, खमध्याद् तावद् ग्रहावधिर्दृग्वृत्ते नतांशः नतांशोन् नवत्यंशः उन्नतांशः भवन्ति, अन्नतांशानां जीवा नतांशज्या औन्नतांशानां जीवा शङ्कुः इति उच्यते। पारिभाषिकपदम् इदं स्वीकृतम् अस्ति। यथा दृग्वृतं नतांश उन्नतांशज्ञानम् अत्र सारल्येन वर्णितं वर्तते, अस्मिन् चित्रे पश्यन्तु कथम् एतेषां विभाजनं वर्तते, एतस्य परिचयः क्रियते चेत् अग्रे पश्यन्तु ध्रुव दक्षिणोत्तरध्रुवौ,
क क दक्षिणोत्तर कदम्बौ क्रा ग ग्र द्रि इति क्रांतिव्रतम ग्र क्रांतिव्रते ग्रहस्थानम क छि क क्षितिजव्रतम एवं द्रि न ग्र ख दृग्व्रतम क ग्र नतांसाह ग्र न उन्नतांसाह इति वर्णिताः सन्ति। निरक्षख मध्याद ग्रहगत ध्रुवप्रोत व्रत नाड़े व्रत संपातावधिर नाड़ी व्रते नतकालांसा तत्संपातादेव क्षितिज अहोरात्र संपातगत ध्रुवप्रोतावधिर नाड़े व्रत उन्नतांकलांसाः समस्थानात् ध्रुवावधिरथवा खमध्यात् निरक्षीय खमध्यावधिर जाम्योत्तर व्रते क्षांसाः भवन्ति। अक्षांसो न नवत्यंशः लंबांसः ध्रुवात् खमध्यावधिर अथवा निरक्ष खमध्याद् दक्षिण समस्थानावधिर जाम्योत्तर व्रते तिष्ठन्ति। अत्र यदि अस्माभिः विचार्यते चेत् किं भवति, दक्षिणोत्त दक्षितिजोन मण्डलयोर् मध्ये अहोरात्र व्रते कुज्या चापांसः ती च त्रिज्या व्रते परिणतः सन्तः चरचापांसः भवन्ति। अर्थात अहोरात्र क्षितिज व्रत संपात गत ध्रुव प्रोत व्रतम यत्र नाड़ी व्रते लग्नम तस्मात् पूर्व स्वस्तिक अवधिर नाड़ी व्रते चरचापांसः एवं ध्रुव स्थानाद् द्वय गत सूत्रम ध्रुव सूत्रम भवति। समस्थान गत सूत्रम समसूत्रम, पूर्वापर स्वस्तिकम गतम पूर्वापर सूत्रम, कोणस्थान गतम कोण सूत्रम भवति, ऊर्ध्वाधर खस्वस्तिकम गतम सूत्रम ऊर्ध्वाधर सूत्रम एवं निरक्षोर्ध्वाधर खमध्यगतम सूत्रम निरक्षोर्ध्वाधर सूत्रम। अनेन प्रकारेण सूत्रस्य परिकल्पना आचार्येण कृता वर्तते। अत्र किं भवति, अहोरात्र क्षिति संपातगत सूत्रम सोदयास्त सूत्रम भवति, तथा च अहोरात्र उन्मंडल संपात द्वयगतम सूत्रम निरक्षोदयास्तम उदयास्त सूत्रम वा भवति इति। अत्र नतकालांश कोटि जा सूत्राभिधा भवति इति। वस्तुतः पूर्वापर व्रतस्त सूर्यात् क्षितिजो परिलंबः समसंकुः भवति, उन्मंडलस्त सूर्यात् क्षितिजे उन्मंडल संकुः, याम्यत्तर व्रतस्थरभे क्षितिजो परिलंबो मध्य संकुः भवति, कोण व्रतस्थ सूर्यात् क्षितिजे लंबः कोण संकुः, तथा च इष्टस्थानस्थ दिनकरात् क्षितिजे इष्टसंकुः भवति इति ज्ञेयम्। मित्राणि, पूर्वापर व्रतस्य सूर्यात् सोदयास्त सूत्रोपरि लम्बः तद्धृति भवति, तद्धृति सतु संकुमूलान्तरं संकुतलं भवति, संकुमूलात् पूर्वापर सूत्रे लम्बो भुजसंज्ञकः भवति, तथा च सोदयास्त सूत्रात् पूर्वापर सूत्रे यत् लम्बो भवति सो अग्र इति संज्ञया उच्यते, इष्टस्थानात् सोदयास्त सूत्रोपरि लम्ब इष्टहृति, एवमेव तावत् मूलात् शङ्को मूलान्तरं संकुतलं भवति। पुनश्च यत् अग्रिमा परिभाषा वर्तते तद्वर्तते दृग्व्रत क्षितिज व्रत संपातात् पूर्वापर व्रते लम्बो दिग्ज्या भवति, अस्याश्चापं दिगंसः, एवमेव दृग्व्रत क्षितिज व्रत संपात द्वयगत सूत्रम दृगकुज सूत्रम भवति इति। तथैव ग्रहगत कदम्ब प्रोत व्रते ग्रहबिम्बात् क्रांति व्रतावधि सरः, अग्रहबिम्बात् कदम्बावधि सरकोटिः, ग्रहबिम्बात् नाड़ी व्रतावधि ध्रुव प्रोत व्रते स्पष्टा क्रांतिः, तस्मादेव क्रांति व्रतावधि स्पष्ट सरः भवति इति। एवमत्र तस्मादेव क्रांतिव्रतावधि स्पष्टसरः भवति इति। क्रांतिव्रतम क्षितिजे यत्र लग्नम तल्लग्नम इति उच्यते, पूर्व क्षितिजे पश्चिम क्षितिजे, पूर्व क्षितिजे पूर्व तावदुदय लग्नम, पश्चिम क्षितिजे सप्तमम लग्नम, क्रांतिव्रतेन जाम्योत्तर व्रत ऊर्ध संपातः यः भवति स तु दशम लग्नम, अधः संपातो यत्र भवति स चतुर्थ लग्नम इति भवति। लग्नात् तावत् अनेन प्रकारेण पूर्वापर सूत्रेपि एतस्य ज्ञानं कर्तुं शक्यते। पश्यन्तु तावत् उदय सप्तम दशम चतुर्थ लग्नानां स्थिति कीदृशी भवति, अत्र सारल्येन अस्मिन् आलेखचित्रे दर्शितम् अस्ति, तद्वशादि तस्य ज्ञानं सारल्येन कर्तुं शक्यते। एतस्य परिचयः यथा ध्रुव दक्षिणोत्तर ध्रुवस्थानं, क क कदम्ब क्षेत्रे तावत् भवतः,
द उ च अ क्रांतिव्रतम क उ क अ क्षितिजव्रतम एवमिव ध्रुव द क ध्रुव च जाम्युत्तरव्रतम उ उदय लग्नम अ अस्त वा सप्तमम लग्नम एवमिव द दशम लग्नमम च चतुर्थ लग्नमिति व्याख्यातम अस्ति। लग्न स्थानात् नवत्यंशे न विहितम व्रतम दृक्षेप व्रतम भवति तस्मिन् क्रांति व्रते न ऊर्ध्वसंपातो वितृभलग्नम भवति। दृक्षेप व्रते खमध्याद् वितृभावधिर् दृक्षेप चापांसः तेषां ज्या दृक्षेपः भवति इति। दृक्षेपानां कोटिज्या दृग्गतिर्वा वितृभि शङ्कु इति उच्यते। सूर्यः क्रांति व्रते भ्रमति, अन्ये ग्रहाः विमण्डले भ्रमन्ति। क्रांते व्रत चंद्र विमंडल संपात राहुर्वा पातो इति उच्यते। ग्रह बिंबात नवत्यंशेन भीतं व्रतम ग्रह क्षितिज व्रतम तस्मिन् नाड़ी क्रांते व्रतांतरम अयन बलनांसः नाड़ी पूर्वापरांतरम अक्षबलनम दक्षिण क्षितिज एव ग्रह बिंबगत ध्रुव कदंब प्रोत वृत्तयोर अयन बलनम इति भवति। ग्रहगत ध्रुव समप्रोत वृत्तांतरम आक्षबलनम इति एवं च समकदंब प्रोत वृतांतरम स्पष्ट बलनम तदेव पूर्वापर क्रांति वृतम उपकल्पितमस्ति। वस्तुतः मेषादि राशि स्थिति सूर्ये सति मध्याह्न समये द्वादश संकोह छाया पलभा नामना व्यपदिशा वर्तते। तद्वशात् बहुनाम क्षेत्राणाम तावत् सजातीय अक्ष क्षेत्रीय बहुविधानाम तावत् क्षेत्राणाम संसाधनम अत्र कर्तुं शक्यते। तत्र मूल रूपेण पलभा तस्य तावत् पलकरणः द्वादशांगुल संकुः एतस्यैव महत्त्वं शास्त्रेषु अंगीकृतं वर्तते। ग्रहात् पूर्वापर वृतावधि समप्रोते भुजचापं तत्कोट्यंशेन समस्थानात् द्वितीयम् उपवृत्तम् अपि भवति। अतः बहूनि एतानि चानि क्षेत्राणि सन्ति येषां ज्ञानम् अस्मात् तावत् कर्तुं शक्यते। बहूनि एतादृशानि तावत् व्रतानि सन्ति येषां ज्ञानं पारिभाषिकपदेन सारल्येन भवितुं शक्नोति। मित्राणि इदानीं पाठस्यास सारांशिका विचार्यते सारश्च निरूप्यते चेत् किं भवति। पारिभाषिकपदज्ञानं महत्वपूर्णरीत्या प्रतिपादितमस्ति अत्र। वृत्तीयक्षेत्रे विविधस्थितीनां वर्णनमपि अत्र लभते। सिद्धांतशास्त्रे प्रतिपादित विविध क्षेत्राणां वर्णनम् अपि अत्र कृतमस्ति। वलन सदृशानि पारिभाषिक पदानि अतीव सारल्येन तावत् वर्णितानि सन्ति। लम्बस्य विविधोपपत्तीनां निरूपणम् अपि सविस्तरेण शङ्कुसहितं कृतमस्ति। गोलीय प्रपञ्चानां सविस्तरेण अत्र चर्चा निरूपिता वर्तते। अतः पारिभाषिक पदज्ञानम् अत्र अवश्यमेव करणीयम्। अन्तिमे अध्याये एतस्य अतीव महत्त्वपूर्णं स्थानं मत्वा सर्वेषां त्रिकोणमिति रेखागणित गोलीयरेखागणित प्रभृति तावत् ग्रन्थेषु अन्विष्य एतस्य स्थापना एतस्य महत्त्वपूर्णं तथ्यात्मकं वर्णनम् अत्र कृतम् अस्ति। अतः भवद्भिः अवश्यमेव अध्येतव्यम्। अत्रैव मया विरम्यते। जयतु भारतम्, जयतु संस्कृतम्।